श्रीमन्नारायणीयं दशकं 31। प्रीत्या दैत्यः तव तनुमः प्रेक्षणात् सर्वदापि त्वामाराध्यन् अजितरचयन् अञ्जलिं सञ्जगाद। मत्तः किं ते समभिलषितं विप्रसूनो वद त्वं व्यक्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये। तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽपि अस्योत्सेकं शमयितुमनाः दैत्यवंशं प्रशंसन्। भूमिं पादत्रयपरिमितां प्रार्थयामासित त्वं सर्वं देहीति तु निगदिते कस्य हास्यं न वा स्यात्। विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनेति आलपत्वां सदृप्यन्। यस्मादत्पाद त्रिपदपरिपूर्त्य क्षमक्षेपवादान् बन्धं चासौ अगमदधरोऽपि गाढोपशान्त्यै। पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामे दतोऽयं। दैत्याचार्यः तव खलु परीक्षार्थिनः प्रेरणार्थं मामादेयं हरिरयमिति व्यक्तमेवाभवाशे। याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः। विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयतोयपूर्वं। निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुरुषयः सामरा पुष्पवर्षं। दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैः अवर्धदवधीकृत्य विश्वाण्डभाण्डं। त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितो यैः असिजदपुनाद् यज्जलं विश्वलोकान्। हर्षोत्कर्षात् सुबहुनृते केचरैरुत्सवेऽस्मिन् भैर्यं निघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली। तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैः भवदनुचरैः सङ्गता भङ्गमापन्। कालात्मायं वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैः इति बलिगिरा ते तपातालमापुः। पाशैर्बद्धं बदगपतिना दैत्यमुच्चैरवादीः तार्तीकं दिश मम पदं किं न विश्वेश्वरोऽसि। पादं मूर्ध्ने प्रणय भगवन् इत्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन् अस्तवीत्वा। दर्पोचित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिवविजयी वासवत्वं च पश्चात्। मत्सायुज्यं भज च पुनरिति अन्वगृह्णा बलिन्तं विप्रैः सन्तानितमकवरग पाहि वातालयेश। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।